नन्दनो भवान् अखिलदेहिनाम् अन्तरात्मदृक् विघ्नसारथितो विश्वगुप्तये सखौ देवान् सात्वतां कुले विरचिताभयं वृष्णिदुर्यते चरणमीयुषां संसृतिर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिना श्रीकराग्रहम् व्रजजनार्तिहन् वीरयोषिता निज जनस्मया ध्वंसनस्मिता भज सखे भवात् किङ्करिष्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणकुचेषु न कृन्दिरिच्छयम् मधुरया गिरा बल्गुवाक्यया बुधमनोज्ञया पुष्करीक्षणा विधिकरीरिमा वीरमुह्यते रथरसेधुना प्याययशुना तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जना प्रहसितं प्रिया प्रेमवीक्षणं विरहणं च ते ध्यानमङ्गलम् रसिसंविदो या हृदि स्पृशा कुहकनो मना क्षोभयन्ति चलसि यद्व्रजाच्चारयन् पशून् नलिनसुन्दरं नाथ ते पदम् शीलतीर्णाङ्कुरे सीदते तिना कलिलतां मना कान्त गच्छति दिनपरीक्षये नीलकुन्तलैर्वनरुहाननं बिभ्रदावृतं घनरजस्वलं दर्शयन् मुहुर्मनसि न स्मरं वीरयक्षसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदे चरणपङ्कजं शान्तनं च ते रमणनस्तने स्वपर्यादिहन् सुरतवरधनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागविस्मारणं नृणां वितरवीरनास्ते धरामृतम् अटति यद्भवानहन्निकाननं त्रुटियुगायते त्वामपश्यतं कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्षतां पक्ष्मकृद्दिशाम् पतिसुतान्वया भातृबान्धवान् अतिविलङ्घ्यतेऽच्युता गता गतिविदस्तवो गीतमोहिता कितवयोषिता कस्ते जिन्निषि रसिसंविदं मृच्छयोदयं
प्रहसिताननं प्रेमवीक्षणं बृहदुराश्रयो वीक्षदामते मुहुरतिस्पृहा मुह्यते मनः व्रजवनोकसां व्यक्तिरङ्गते व्रजनहन्त्यलं विश्वमङ्गलं त्यजमनाक्षणास्त्वस्पृहात्मना स्वजनहृद्दुजां यन्निषोदनम् यत्तेषु जातुचरणां बुरुहं स्तनेषु भीताशनै प्रियदधि महि कर्कशेषु तेनाटभीमटसिताद्व्यथतेन किं स्वेत् कुर्पादिभिर्भ्रमति धीर्भवदायुषां नः ओम स्वस्ति श्री श्रीमद्भागवते महापुराणे पारमहंस्यां सहितायां दशमस्कन्धे रासक्रीडायां गोपीगीतनामये